अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। अस्माकं इदानीं पर्यन्तं वयम् अस्माकं विषयत्रयम् इति वयं कृतवन्तः। तत्र वेदब्रह्मप्राप्ति प्रथमं तु ब्रह्मस्वरूपं प्रतिपादितं प्रथमकारिकातः चतुर्थकारिकापर्यन्तं। तदनन्तरं पञ्चमतः दशमकारिकापर्यन्तं वेदब्रह्मप्राप्ति तस्य प्रतिमा। एकादशतः द्वाविंशतिपर्यन्तं वेदस्य प्रधानाङ्कस्य व्याकरणस्य प्रयोजनानि। त्रयोविंशतितः नवविंशतिपर्यन्तं शब्दनित्यता एव व्याकरणनिर्माणस्य हेतुः इति शब्दनित्यतां तत्र प्रतिपादितम्। एतावत्पर्यन्तम् उक्त्वा इदानीम् अग्रे त्रिंशत्तमकारिकातः सा कारिका भवताम् अत्र यद् मम PDF मध्ये नास्ति, अहं पश्यामि भवतां सर्वेषां हस्ते पुस्तकं स्यात्। यदि पुस्तकं नास्ति चेदपि चिन्ता नास्ति, अहं तां कारिकां प्रेषितवान् अस्मि। तर्हि भवन्तः ततः अपि द्रष्टुं शक्नुवन्ति। तर्हि एवमस्ति। इदानीम् इतः आरभ्य 30तः 5 कारिकाः 30, 31, 32, 33, 34 पञ्चकारिकाः इतः। तत्र आगम इति प्रमाणस्य अहं पूर्वमेव उक्तवान्, यदा एतेषां वाक्यपदीयस्य तत्र प्रमाणानां विचारसन्दर्भे आगमप्रमाणविषये अपि अहम् उक्तवान् आसम्। भवन्तः स्मरन्ति तत्, यदा ग्रन्थान् अपेक्षया यदा वाक्यपदीयकारस्य मते कानि प्रमाणानि इति तत्र आगमः इति शब्दः इति, आगमः इत्युक्ते शब्दः इत्यर्थः, शब्दप्रमाणम् अर्थात् पूर्णरूपेण शब्दप्रमाणमेव आचार्यः अङ्गीकरोति। शब्दप्रमाणस्यैव अपरनाम आगमः इत्युच्यते। शब्दः आगमः इति उच्यते। तस्य किमस्ति, पूर्णरूपेण प्रत्यक्षानुमान इत्यादिकं किञ्चिदेवं वदति चेदपि मुख्यतः शब्दप्रमाणं समर्थयितुमेव आचार्यस्य महती प्रवृत्तिः जाता अस्ति। शब्दप्रमाणं तदेव आगम इति उच्यते। तर्हि आगमप्रमाण अथवा शब्दप्रमाणमिति एकस्मिन्नेव अर्थे आचार्येण अत्र प्रयुज्यते। तर्हि तादृशस्य आगमप्रमाणस्य सिद्धि अनुमान अपेक्षया आगमप्रमाणस्य अनुमानम् अपेक्षया अतिरिच्य आगमप्रमाणस्य सिद्धि इति पञ्चकारिकाणां विषयः। साधुत्वज्ञानं, शब्दानां साधुत्वज्ञानाय आगमस्य आवश्यकता। अनन्तरं किं किं तर्कविषये, अनन्तरम् अवस्थादेश भेदेन शक्तिभेदः, अनुमानेन वस्तुसिद्धेः असम्भवत्वम् इत्यादि विषये अत्र चर्चा भवति। अत्र पञ्चकारिकाभिः आचार्यः पञ्चभिः कारिकाभिः मम तत्र यदा ग्रूप् मध्ये स्थापितवान् तत्र भवन्तः द्रष्टुं शक्नुवन्ति।
वयम् आरम्भं कुर्मः इदानीं 30तमकारिका कारिकाम् एकवारं पठित्वा वयम् अग्रे गच्छामः इदानीं कारिकामहं वदामि भवन्तः अपि तद् एकवारम् अनुवदन्तु तदनन्तरं वयम् अग्रे गच्छामः न चागमादृते धर्मः न चागमादृते धर्मः तर्केण व्यवतिष्ठते तर्केण व्यवतिष्ठते ऋषीणामपि यज्ञानम् ऋषीणामपि ज्ञानं तदप्यागमपूर्वकम् तदप्यागमपूर्वकम् पुनरेकवारं पठामः न चागमादृते धर्मः न चागमादृते धर्मः ऋषीणामपि तदप्यागमपूर्वकम् एवं तर्हि अत्र एतस्याः कारिकायाः किञ्चित् अवतारिकां वदामि तत्र एवमस्ति शब्दस्य साधुत्वम् अनुमानप्रमाणेन साधयितुं न शक्यते इति अत्र आचार्यः प्रतिपादयति शब्दस्य साधुत्वम् अयं शब्दः साधुः शिष्टप्रयुक्तत्वात् यदा गोशब्दवत् इति तर्कद्वारा एतस्य शब्दसाधुत्वज्ञानस्य किं वदामः तन्निर्णयं कर्तुं वयं न शक्नुमः इति आचार्यस्य मतम् तत्र तदर्थं काचित् अवतारिका तत्र आचार्येण तत्र उक्ता अस्ति तत्र एवमस्ति तर्के एवं भवति अयं शब्दः साधुः शिष्टप्रयुक्तत्वात् इति तर्हि तत्र एवमस्ति एवं तर्कात् साधुत्वज्ञानस्य सम्भवः अस्ति खलु इति पूर्वपक्षम् यदि एवम् एकेन सरलेन मार्गेण यदि तत् कार्यं भवति तदर्थम् एक अर्कमधुन्यायः इति कश्चन न्यायः अस्ति तत् कथमस्ति इत्युक्ते मधुअर्कन्यायः इत्युक्ते अर्क इति वृक्षः अर्क इति कार्पासः कार्पासवृक्षः अर्कवृक्षः इति अर्क इति अर्के चेत् मधुविन्देत पुनः पर्वते पर्वतं किमर्थं व्रजेत् इति तदा अस्ति यदि मधु यदा भवतां पुरतः मधु यदि अर्के प्राप्नोति तर्हि पुनः मधु अन्विष्य पर्वतादिषु किमर्थं भ्रमणं करणीयम् इति अर्थात् यदा भवतां पुरतः सरलतया यदि प्राप्नोति यत् कार्यं पुनः तद् अन्विष्य महदा कष्टेन इतस्ततः किमर्थम् अन्वेष्टव्यम् इत्यर्थे अर्कमधुन्यायः इति न्यायः अस्ति अर्के चेत् मधुविन्देत इति पर्वतं किं प्रचेत् इति तत्र पूर्णमस्ति तस्य तर्हि विषयः एषः तर्हि यदि वयं शिष्टप्रयुक्तत्वात् ये शिष्टजनाः यद्यद् वदन्ति तद् श्रुत्वा अयं साधुः शिष्टप्रयुक्तत्वात् इति वयं निर्णयं कर्तुं शक्नुमः ये शिष्टाः वदन्ति तर्हि तथा प्रयोगं कर्तुं शक्नुमः चेत् पुनः वयं किमर्थं व्याकरणं पठामः पुनः शब्दसाधुत्वस्य ज्ञानाय एतस्य का आवश्यकता अस्ति वयम् अनुमानेन कर्तुं शक्नुमः पश्यतु एषः शिष्टः सः एतस्य शब्दस्य प्रयोगं कृतवान् तेन कारणेन अयं शब्दः साधुः इति वयम् अनुमानेन तत् कार्यं कारयितुं शक्नुमः तर्हि एवं सरलेन मार्गेण उपायेन वयं तत् ज्ञातुं प्राप्तुं शक्नोति चेत् पुनः किमर्थं वयम् इदानीम् अन्यशास्त्रस्य अध्ययनं कुर्मः तस्य का आवश्यकता अस्ति इति
प्रश्नः। तदनन्तरं तत्र एतदर्थमेव एकं न्यायं सः उक्तवान्, अयं साधुः शिष्टप्रयुक्तत्वात् गोशब्दवत् इति। तर्हि यदि तर्कादेव साधुत्वज्ञानं भवति तर्हि पुनः व्याकरणस्य आवश्यकता का अस्ति? व्याकरण आगम अपेक्षा का? साधुत्व शब्द व्यवस्थार्थे व्याकरण अपेक्षा नास्ति। एवम् अनुमानेन कर्तुं शक्नुमः इति एकः विषयः। अपरं किं वदन्ति? तथा च महाभाष्यस्य पस्पशान्निके चर्चितः विषयः अस्ति। महाभाष्यस्य पस्पशान्निके वदति लोकान्नो वैदिकाः शब्दाः, लोकान्नो वेदान्नो वैदिकाः शब्दाः सिद्धाश्च लोकाच्च लौकिकाः इति। लोकान्नो लौकिकाः शब्दाः सिद्धाः, वेदाच्च वैदिकाः शब्दाः, तेन अनर्थकं व्याकरणम् इति केचन वदन्ति मूर्खाः। किं वदन्ति? लोकव्यवहारात् वयं लौकिकान् शब्दान् अवगन्तुं शक्नुमः, वेदात् वयं वैदिकान् शब्दान् अवगन्तुं शक्नुमः। तर्हि लोकात् नो लौकिकाः शब्दाः सिद्धाः, वेदाच्च वैदिकाः शब्दाः अपि सिद्धाः। महाभाष्ये पस्पशान्निके तत्र व्याकरणप्रयोजनविषये कस्य कृते व्याकरणं कृतम् इति चर्चा तस्मिन् सन्दर्भे इदं चर्चितमस्ति। वेदान्नो वैदिकाः शब्दाः सिद्धाः, लोकाच्च लौकिकाः, अनर्थकं व्याकरणम् इति तत्र चर्चितः। तर्हि तत्र एवं तर्कः, एवं एषः अपि तर्कः। कारणं लोकाद् वयं लौकिकान् शब्दान् श्रुत्वा पठामः, वेदाद् तर्हि व्याकरणस्य आवश्यकता का इति यत्र कुत्रचित् प्रतिबन्धात् तर्क अनवतारः। तत्र आचार्यः किं वदति? एतत् श्रुत्वा आचार्यः तान् किमर्थमिति वदति? तत्र महाभाष्यस्य एकां पङ्क्तिम् अहं वदामि, तदनन्तरं तत्र वदति तेभ्यः ये एवं वदन्ति। कथं वदन्ति? वेदान्नो वैदिकाः शब्दाः, लोकान्नो लौकिकाः शब्दाः, अनर्थकं व्याकरणम् इति ये वदन्ति तेभ्यः विप्रतिपन्नबुद्धिभ्यः अध्येतृभ्यः, ते विप्रतिपन्नबुद्धिभ्यः अध्येतृभ्यः एतादृशछात्राः इदानीन्तनकालेपि सन्ति। ते वदन्ति व्याकरणस्य आवश्यकता नास्ति, वयं साहित्यं पठामः, वयं दर्शनं पठामः, वयम् एतत् पठामः, ततः शब्दानाम् अवगमनमपि भवति, व्याकरणस्य किं प्रयोजनम् इति कथ्यमानाः बहवः सन्ति इदानीन्तनकालेपि। तर्हि तादृश अध्याताराः बहवः सन्ति, परन्तु ते एतत् न जानन्ति तादृश अध्ययनेन तत् पूर्ण अवगमनं तु न भवति, कदापि न भवति। तेन कारणेन भवन्तः आजीवनं पुस्तकं पठित्वा, एतादृश पुस्तकानि पठित्वापि यदि व्याकरणज्ञानं नास्ति, कदापि नवीनस्य पुस्तकस्य अवगमनं न भवति स्वयम् इति एवमस्ति। तर्हि महाभाष्येपि एतदेव आचार्यः वदति, तत्र किं तेभ्यः एवं विप्रतिपन्नबुद्धिभ्यः अध्येतु इदं शास्त्रम् अन्वाचष्टे। अर्थात् आचार्यः मित्ररूपेण इदं शास्त्रम् अन्वाचष्टे। किम्? इमानि प्रयोजनानि अध्येयं व्याकरणम् इति। तत्र व्याकरण अध्ययनस्य प्रयोजनानि, किमर्थं व्याकरण अध्ययनस्य प्रयोजनानि कथितानि? तर्हि एवं ये अध्येतारः चिन्तयन्ति तान् आचार्यः तेभ्यः मित्ररूपेण आचार्यः वदति एतानि प्रयोजनानि, एतेन कारणेन व्याकरणस्य अध्ययनं करणीयम् इति तत्र उक्तं। तर्हि तर्केण वा अनुमानेन वा तत्कार्यं न भवति इति तत्र एतादृश यदा यदा एवं लोकान्नो लौकिकाः शब्दाः, वेदाद् वैदिकाः शब्दाः, अनर्थकं व्याकरणम् इति पक्षः। अर्थे चेत् मधुविन्देदा इति न्यायानुसारम् अयं साधुः शिष्टप्रयुक्तत्वात् गोशब्दवत् इति तर्कः। इति एतत् सर्वं मनसि निधाय तर्हि तत्र साधुत्वज्ञानविषये पूर्वोक्तसंशयानां
अर्थात किमर्थं व्याकरणम् इति शङ्काम् अनुमानेन चलति खलु तर्केण चलति खलु तर्हि किमर्थम् एतद् व्याकरणम् इति शङ्कां समाधातुम् अतीन्द्रियार्थस्य तर्कागम्यत्वं पञ्चभिः श्लोकैः आह इति एतस्य अवतारिका अर्थात अतीन्द्रियार्थस्य तर्क अगम्य तर्हि वयम् एकैक तत्र इदानीन्तन प्रथमकारिकां तत्र वयं पठितवन्तः प्रथमकारिकायाः विवरणं पश्यामः इदानीं तत्र प्रथमकारिका तस्याः विवरण तस्याः कारिका न च आगमादृते धर्मः तर्केण व्यवतिष्ठते ऋषीणामपि यज्ञानं तदप्य आगमपूर्वकम् इति तत्र उक्तम् तर्हि तत्र एवमस्ति एकवारं न च पदच्छेदं पश्यामः न च आगमाद् ऋते धर्मः तर्केण व्यवतिष्ठते इति व्यवतिष्ठते इति कुत्रचित् अस्ति व्यपतिष्ठते इत्यपि अस्ति व्यवतिष्ठते इति वयं पश्यामः ऋषीणाम् अपि यद् ज्ञानं तदपि आगमपूर्वकम् इति उक्तम् ऋषीणामपि यद् ज्ञानं भवति तद् आगमपूर्वकम् इति उक्तम् तर्हि तत्र अन्वयः धर्मः धर्मः नाम किमस्ति धर्मो नाम तत्र किमस्ति तत्र साधु साधु अथवा साध्वर्थबोधः एवं तत्र किं भवति यागादिः इत्यपि धर्मः इत्यस्य अर्थः अस्ति धर्मः यागादिः इत्यपि अर्थः अस्ति तत्र धर्मः आगमादृते तर्केण न व्यवतिष्ठते इति प्रथमपङ्क्तेः अन्वयः धर्मः नाम यागादिः यागादिरेव धर्मः इति मीमांसायां यागादिरेव धर्मः इति धर्मो नाम किं कः इति विषयः इति तत्र मीमांसाशास्त्रे यागादिरेव धर्मः इति तत्र उच्यते अर्थात् धार्मिकः धार्मिकादि व्यावहारिक ज्ञानम् इति अर्थः तर्हि यागादिः नाम धर्मः आगमादृते आगम अक्षेण आगमादृते इत्युक्ते आगमम् अनाश्रित्य इत्यर्थः आगमादृते इत्युक्ते आगमम् अनाश्रित्य तर्केण तर्कशास्त्रेण तर्केण केवलम् अनुमानेन हेतुवादेन न व्यवतिष्ठते तस्य व्यवस्थां कर्तुं वयं न शक्नुमः इति तस्य आशयः व्यवतिष्ठते इत्युक्ते किमस्ति यदा उदाहरणं तत्र अस्ति यदा यदा वयम् आगमानाम् इति अत्र व्याकरणशास्त्रेपि एवं तद् अप्लिकबल् अस्ति अस्माकं शब्दसाधुत्वविषयः तत्र यज्ञपक्षे तु यागादि यदा उदाहरणं तत्र वयं हेतुवादेन कथं कर्तुं शक्नुमः यदा स्वर्गकामो यजेत इति अस्ति स्वर्गकामो यजेत इत्यत्र यः यागं करोति सः स्वर्गं प्राप्नोति इति वयं हेतुवादेन समर्थनं कर्तुं शक्नुमः वा हेतुवादेन कथं वयं कर्तुं शक्नुमः तत्र आगमः शब्दः आगमः एव प्रमाणं शब्दः एव प्रमाणं केषां शब्दः आप्तवाक्यं तद् वयं पूर्वमेव उक्तवन्तः अस्माकं शब्दो नाम वयं पूर्वम् उक्तवन्तः आप्तस्य वाक्यं रागादिवशादपि शिष्टेभ्य आगमात् सिद्धाः इति कारिकां स्मरतु शिष्टेभ्य आगमात् सिद्धाः इति तत्र शिष्टशब्दस्य वयम् उक्तवन्तः शिष्टो नाम आप्तः तत्र रागादिवशादपि न अन्यथावादी इति वयं पूर्वम् उक्तवन्तः तर्हि एवमस्ति तद् यागादिः आगम अनपेक्षेण तस्य स्वर्गसाधनत्वं न निश्चीयते हेतुवादेन तु तत्र तत्र व्याप्यव्यापकभावः तु न भवति हेतुवादे तु भवति खलु धूमः व्याप्यम् अग्निः व्यापक इत्यादि इत्यादि व्याप्यव्यापकभावः तत्र भवति यागः माने यागस्य स्वर्गसाधनत्वविषये तु व्याप्यव्यापकभावस्य कुत्रापि अदृष्टत्वात् तत्र तर्कप्रवृत्तिः तु न भवति
यदा वयं यत्र यत्र अग्निः तत्र तत्र यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसे इत्यादिकं वयं वदामः तद्वत् हेतुवादेन वयं यज्ञस्य यागस्य स्वर्गसाधनत्वं कथं कर्तुं शक्नुमः? कोऽपि वा स्वर्गं गत्वा अस्मान् उक्तवान् वा अहं स्वर्गं प्राप्तवान् इति? यथा इति वयं किं व्याप्तिं तत्र दर्शयामः? कर्तुं न शक्नुमः वयं। तेन कारणेन तत्र व्याप्तिग्रह अभावेन तत्र व्याप्तिं वयं दर्शयितुं न शक्नुमः इति तर्कस्य प्रवृत्तिः न भवति। तत्र तर्केण न भवति। तर्हि तत्र प्रमाणं किमस्ति? आगमः प्रमाणं, तत्र शब्दः प्रमाणं, तत्र आचार्याणां शिष्टानाम् आप्तानां शब्दः एव तत्र प्रमाणं भवति। तत् तर्केण तु न व्यवस्था भवति तस्य इति आचार्यः वदति। धर्मः यागादिः आगमादृते तर्केण न व्यवतिष्ठते, न तत्र तस्य व्यवस्था भवति इति। एवं तत्र एवमेव तत्र व्याकरणविषयेपि एवमेव अस्ति। यदा तर्केण तत्र यागस्य स्वर्गसाधनत्वं यदा भवितुं न अर्हति तद्वदेव अस्ति। तेनैव प्रमाणेन यदा मीमांसाशास्त्रे तदा उच्यते तद्वदेव व्याकरणशास्त्रेऽपि तत्र शब्दसाधुत्वज्ञानं नाम तर्केण व्यवस्थातुं न शक्नोति इत्याशयः। तर्हि ऋषीणामपि यत् ज्ञानं ऋषीणाम् इत्युक्ते येषाम् अतीन्द्रिय शक्तिः अस्ति तादृशानां ऋषीणां, ये अतीन्द्रियाः योगिनः ये भवन्ति ते ऋषयः, तेषां ऋषीणामपि यत् ज्ञानमस्ति, यत्किमपि ज्ञानमस्ति तत् ज्ञानं कीदृशमस्ति? तत् ज्ञानम् अपि तदपि आगमपूर्वकम् इति उक्तम्। ऋषीणामपि यत् अतीन्द्रियार्थविषयकं प्रादिभं ज्ञानम् इत्युच्यते, प्रतिभापूर्णं ज्ञानं। ऋषीणां यत् ज्ञानं, कीदृशं ज्ञानम्? अतीन्द्रियार्थविषयकं ज्ञानं। तेषां ज्ञानम् अतीन्द्रियार्थकं भवति। तद् इन्द्रियमतिक्रम्य इति अतीन्द्रिय। तर्हि अतीन्द्रियार्थविषयकं प्रादिभं ज्ञानम् इत्युक्ते प्रतिभायुक्तं ज्ञानं भवति। तदपि किमस्ति? आगमपूर्वकम् इति। तद् वस्तुतः ऋषीणां कपोलकल्पना नास्ति इत्यर्थः, न स्व उत्प्रेक्षापूर्वकम् इति। अतः ऋषीणामपि यत् ज्ञानं भवति तत् ज्ञानमपि कीदृशं भवति? आगमपूर्वकमस्ति इत्युक्ते तस्य आशयः कः? आगमोक्तधर्मेण तपश्चर्यादिना संस्कृतात्मनामेव ऋषित्वेन तदीयज्ञानस्य प्रतिभाख्य धर्मविशेषजन्यज्ञानमूलकत्वम्। अर्थात् सर्वेषाम् एतत् न भवति। तत् केवलम् आगमोक्तधर्मेण, आगमे प्रतिपादितैः धर्मैः किं भवति? आगमोक्तधर्मेण तपश्चर्यादिकं कृत्वा संस्कृतात्मनामेव, तेषाम् आत्मा यदा संस्कृतं भवति ततः एव ऋषित्वं भवति, तत् ज्ञानात् प्रतिभा भवति। ततः ते किं कुर्वन्ति? आगमज्ञानं भवति, ततः ते शब्दानाम् उच्चारणं कुर्वन्ति। तदेव वस्तुतः किमस्ति? ऋषीणां ज्ञानं भवति। तत् केवलं तर्केण न भवति। ऋषीणामपि ज्ञानं तद् आगमपूर्वकम् अस्ति इति अत्र आचार्यः तर्कस्य खण्डनं करोति। अर्थात् एतादृशज्ञानं तु आगमपूर्वकं भवति, न तु हेतुवादेन सिद्ध्यति इति। तर्हि एवं तदुक्त्वा वयम् अग्रे गच्छामः। तर्हि पुनरेकवारम् अन्वयं पश्यतु। धर्मः आगमादृते तर्केण न व्यवतिष्ठते। धर्मः नाम साधुत्वज्ञानं वा भवतु, व्याकरणशास्त्रविषयकं वयं स्वीकुर्मः, अन्यथा यागादीनां मोक्षसाधनत्वं वा भवतु, स्वर्गसाधनत्वं वा भवतु, उभयमपि आगमादृते
तर्केण न व्यवतिष्ठते अर्थात विना आगमः तर्केण न भवति विना आगमम् अनन्तरं पुनः ऋषीणामपि यत् ज्ञानम् अस्ति तदपि किं भवति आगमपूर्वकं भवति इति एतस्याः कारिकायाः सामान्यतः अर्थः वयम् अग्रे गच्छामः तत्र एतत् कारिकाम् उक्त्वा अग्रिमकारिकां प्रति गच्छामः न चागमादृते धर्मः न चागमादृते तर्केण व्यवतिष्ठते तर्केण व्यवतिष्ठते ऋषीणामपि यत् ज्ञानम् ऋषीणामपि यत् ज्ञानम् तदप्यागमपूर्वकम् तदप्यागमपूर्वकम् एवं तर्हि वयम् अग्रिमश्लोकं पश्यामः तर्हि एतस्य श्लोकस्य पूर्णरूपेण स्पष्टः जातः खलु अर्थः अग्रे धर्मस्य अव्यवच्छिन्नाः इति अस्ति तत्र भवतां पुस्तके यद् मम एतत् टेक्स्ट् पुरतः दृश्यते तत्र टेक्स्ट् मध्ये मुद्रणदोषः अस्ति अव्यवच्छिन्न इति अस्ति अत्र धर्मस्य च अव्यवच्छिन्नाः इति अस्ति धर्मस्य चाव्यवच्छिन्ना पंथानो ये व्यवस्थिता न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते पुनरेकवारं धर्मस्य चाव्यवच्छिन्ना पंथानो ये व्यवस्थिताः न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते तर्हि अत्र विषयः अनुवर्तते तत्र किमस्ति धर्मस्य च अव्यवच्छिन्नाः पन्थानः ये व्यवस्थिताः न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते इति अस्ति धर्मस्य सरलः विषयः अधिकविवरणं तत्र न करणीयमस्ति तर्काद् आगमः प्रबलः इति पूर्वकारिकायाम् अस्माभिः उक्तम् तत्र तर्केण आगमः बाधितः न भवति इति कथयितुम् आचार्यस्य आरम्भः तर्केण आगमः बाधितः न भवति इति अत्र तर्केण धर्मप्रमितिः न भवति तत्र तादृशतर्केण आगमस्य काचित् बाधा न भवति इति वक्तुम् एषा कारिका तत्र वयं पश्यामः कारिकां कारणं पूर्वमहं दीर्घावतारिकां पूर्वतनकारिकायाः निमित्तम् उक्तवान् तत्सर्वं स एव विषयः अत्रापि अनुवर्तते तेन कारणेन इदानीम् अत्र मया अधिकविवरणस्य आवश्यकता मया करणीयस्य आवश्यकता नास्ति धर्मस्य च अव्यवच्छिन्नाः पन्थानः ये व्यवस्थिताः न तान् लोकप्रसिद्धत्वात् कश्चित्
तर्केण बाधते इति अस्ति। धर्मस्य च अव्यवच्छिन्नाः पन्थानः ये व्यवस्थिताः भवन्ति न तान् लोकप्रसिद्धत्वात् कश्चित् तर्केण बाधते इति पदच्छेदः। अन्वयं पश्यामः। धर्मस्य धर्मस्य इत्युक्ते धर्मस्य इति तत्र किञ्चित् एक शब्दः इतोपि अस्माभिः तत्र स्वीकरणीयः भवति। धर्मस्य स्थापकाः इति। धर्मस्य ब्राकेट् मध्ये ददातु। धर्मस्य स्थापकाः ये पन्थानः। धर्मस्य ये पन्थानः इति अस्ति, परन्तु धर्मस्य पन्थानः नाम किम्? तर्हि अस्माभिः किञ्चित् तत्र योजनीयं भवति। धर्मस्य स्थापकाः इति अर्थात् धर्मस्य ये स्थापकाः पन्थानः इति। ये धर्मस्य पन्थानः इत्युक्ते धर्म प्रतिपत्ति उपायाः इत्यर्थः। धर्म प्रतिपत्ति उपायाः इत्यर्थः। धर्मस्य पन्थानः नाम तस्य आशयः नाम अर्थात् धर्मस्थापनाय अथवा धर्मस्य ये स्थापकाः ये पन्थानः सन्ति ते इदानीं सन्ति इति तत्र योजनीयं। धर्मस्य स्थापकाः ये पन्थानः सन्ति ते अर्थात् तत्र सन्ति इति अनन्तरं ते इति च अस्माभिः तत्र अध्याहार्यं। तदा एव अर्थः पूर्णः भवति। भवन्तः सर्वे अन्वयं यावत् शक्यं लिखित्वा स्थापयन्तु इति। तेन अग्रे पुनः एकवारं पठति तर्हि अवगमनं सरलं भवति। धर्मस्य स्थापकाः ये पन्थानः सन्ति ते अव्यवच्छिन्नाः इति तत्र ते अव्यवच्छिन्नाः इति। अव्यवच्छिन्नाः व्यवस्थिताः च भवन्ति इति। अव्यवच्छिन्नाः व्यवस्थिताः च भवन्ति इति तत्र उक्तम्। व्यवस्थिताः इत्युक्ते लोकप्रसिद्धाः इत्यर्थः। व्यवस्थिताः नाम प्रसिद्धाः इत्यर्थः। व्यवस्थिताः इति शब्दस्य कः अर्थः स्वीकरणीयः? ते लोकप्रसिद्धाः इत्यर्थः स्वीकरणीयः। तर्हि ये धर्मस्य स्थापकाः ये पन्थानः सन्ति ते व्यवस्थिताः भवन्ति। पुनः किं? ते अव्यवच्छिन्नाः व्यवस्थिताः च भवन्ति इति। भवन्ति इत्यपि योजनीयं। भवन्ति इत्यपि योजनीयं। तर्हि धर्मस्य स्थापकाः ये पन्थानः सन्ति ते अव्यवच्छिन्नाः व्यवस्थिताः च सन्ति इति प्रथमपङ्क्ति। अव्यवच्छिन्नाः इत्युक्ते येषां विच्छेदः नास्ति इति। सर्वैः शिष्टैः अपरित्यागात् विच्छेदरहिताः इति तस्य अर्थः। तत्र तस्य विवरणे तत्र दत्तमस्ति। पश्यतु। अव्यवच्छिन्नाः इत्युक्ते कः अर्थः? सर्वैः शिष्टैः अपरित्यागात् व्यवच्छेदरहिताः पारम्पर्यक्रमादागताः इत्यर्थः। अव्यवच्छिन्नाः न व्यवच्छिन्नाः। न व्यवच्छिन्नाः इत्युक्ते न विच्छेदरहिताः इत्यर्थः। अव्यवच्छिन्नाः अव्यवच्छिन्नं नाम किमस्ति? यदा व्यवच्छिन्नं नाम विच्छेदः यस्य भवति। अव्यवच्छिन्नं नाम विच्छेदरहिताः इत्यर्थः। विच्छेदरहिताः तस्य विच्छेदः नास्ति परम्परायाः। सा परम्परा अनस्यूततया चलति अग्रे। किमर्थं? सर्वैः शिष्टैः अपरित्यागात् अर्थात् एतां परम्परां व्याकरणशास्त्रस्य शब्दसाधुत्वज्ञानस्य एषा या परम्परा अस्ति तां परम्परां कैरपि शिष्टैः त्यागः न कृतः। केनापि एतत् त्यक्तं नास्ति। तदेव तत्र उक्तं सर्वैः शिष्टैः अपरित्यागात् विच्छेदरहिताः इति। अनन्तरं विच्छेदरहिताः पारम्पर्यक्रमादागताः इति यावत्।
परम्परया आगतमस्ति एतत् एतत् केवलम् एकेन आचार्येण इदानीं कृतमिति नास्ति एतत् तु बहु परम्परया आगतमस्ति तेन कारणेन प्रसिद्धमपि अस्ति एतत् तदा तत्र विशेषणद्वयम् उक्तं तत्र किं धर्मस्य स्थापकाः ये पन्थानः सन्ति ते कीदृशाः भवन्ति अव्यवच्छिन्नाः इत्युक्ते विच्छेदरहिताः पारम्पर्यक्रमात् आगताः द्वितीयं विशेषणं नाम व्यवस्थिताः च सन्ति व्यवस्थिताः इत्युक्ते तस्य आशयः नाम व्यवस्थिताः इत्युक्ते प्रसिद्धाः च सन्ति इत्यर्थः प्रसिद्धाः च सन्ति तर्हि एतद् वाक्यम् एतस्य प्रथमा पङ्क्ति पूर्वपङ्क्तेः एषः आशयः धर्मस्य स्थापकाः ये पन्थानः सन्ति ते अव्यवच्छिन्नाः व्यवस्थिताः च भवन्ति इत्यर्थः तान् पुनः अग्रे पश्यामः लोकप्रसिद्धत्वात् तान् कश्चित् तर्केण न बाधते इति लोकप्रसिद्धत्वात् अर्थात् तान् आगमान् तान् इति तत्र उक्तमस्ति तान् लोकप्रसिद्धत्वात् इति तान् इत्युक्ते कः अर्थः तान् इत्युक्ते पूर्वोक्तान् आगमान् इत्यर्थः तान् इति सर्वनामप्रयोगः तस्य आशयः तान् आगमान् इति तान् आगमान् लोकप्रसिद्धत्वात् इत्युक्ते तत्र लोके तस्य प्रसिद्धिः अस्ति लोके तस्य प्रसिद्धिः अस्ति लोके तद् प्रसिद्धमस्ति इदानीं प्रसिद्धमस्ति इति कृत्वा तत्र किं भवति तत्र लोके कस्यापि विरोधः तस्य नास्ति विरोधः अस्ति चेदेव तत्र तर्कस्य अपेक्षा भवति अत्र विरोधः एव नास्ति लोकप्रसिद्धः अस्ति लोकप्रसिद्धत्वं कथं भवति शिष्ट अनुष्ठानेन प्रसिद्धाः भवन्ति लोकप्रसिद्धाः नाम केन कारणेन लोकप्रसिद्धाः भवन्ति एते आगमाः शिष्टानाम् अनुष्ठानेन शिष्टानाम् अनुष्ठानं यस्य भवति तद् लोकप्रसिद्धमेव भवति तद् कश्चित् तर्केण न बाधते कश्चित् कोऽपि वा एकः आगत्य तर्केण हेतुवादेन नाम हेतुवादेन किं कर्तुं न शक्नोति न बाधते तस्य निषेधं कर्तुं न शक्नोति इत्युक्ते तर्केण